हयाननं हयग्रीवं हारनूपुरशोभितं पीताम्बरधरं देवं हयग्रीवम् उपास्महे। कुण्डेन्दुशङ्खधवलं पद्मपत्रनिभेक्षणं शङ्खचक्रधरं देवं हयग्रीवम् उपास्महे। मुक्तादामसमायुक्तं नेमिकोटिसमप्रभं रत्नकुण्डलकेयूरं हयग्रीवम् उपास्महे। शेषासनसमासीनं लक्ष्मीनीलासमन्वितं श्रीवत्सकौस्तुभधरं हयग्रीवम् उपास्महे। योगासनसमासीनं वेदशास्त्रसमन्वितं सर्ववेदान्ततत्त्वज्ञं हयग्रीवम् उपास्महे। श्वेतवर्णं चतुर्बाहुं वैजयन्ती विराजितं सर्वाभरणसंयुक्तं हयग्रीवम् उपास्महे। मणिपीठसमासीनं मुकुटोज्ज्वलमण्डितं मुक्ताहारधरं देवं हयग्रीवम् उपास्महे। ब्रह्माण्डकोटिगर्भस्थं मन्दहाससुशोभितं सर्वविद्याप्रदं देवं हयग्रीवम् उपास्महे। हयग्रीवाष्टकं पुण्यं ये जनाः समुपासते आयुर्वृद्धिबलं धैर्यं विद्याबुद्धिसुखप्रदम्।